गानविशारदे विलसतु भवती मानससदने विलसतु भवती मानससदने मानससदने। क्षेत्रस्य अधिवासिनीं भगवतीं शारदां नमस्कृत्य अस्मिन् अवधौ अहं किञ्चित् अभ्यासान् कारयितुम् इच्छामि। वयम् अत्र कार्यशालायां स्मः। एषा का कार्यशाला अस्ति? कथालेखन कार्यशाला अस्ति। अस्तु, तर्हि कथा लेखनीया अस्ति, न कथनीया अस्ति, न कथा लेखनीया अस्ति। तर्हि कथा लेखनीया चेत् काचित् कल्पना आवश्यकी। कल्पना आवश्यकी वा न वा? आवश्यकी। तर्हि कल्पना करणीया अस्ति अस्माभिः। विशेषतः एकैकेन अथवा एकैकया वा कल्पना करणीया अस्ति। कल्पनायाः विकासः भवेत्। कल्पनायां दारिद्र्यं न कुर्युः। यथेच्छं कल्पनां कर्तुम् अर्हन्ति। अत्रैव उपविश्य कल्पनालोके विहरन्तु। इदानीं सर्वेषां समीपे तत्र टिप्पणीपुस्तकं दत्तमस्ति न वा? अस्ति। लेखनी अस्ति, सर्वेषां समीपे अस्ति। तर्हि एकैकेनापि लेखनीयमस्ति, कल्पना करणीया अस्ति। तर्हि कल्पना करणीया चेत् कोऽपि विषयः आवश्यकः किल? करणीयः वा न? मास्तु वा? कल्पना करणीया नाम विषयः आवश्यकः। विषयं विना कथं वयं कल्पनां कर्तुं शक्नुमः? विषयं विना कल्पनां कर्तुं शक्यते वा? न शक्यते। तर्हि कल्पना करणीया। तन्निमित्तम् अभ्यासः करणीयः। इदानीं तन्निमित्तम् एषः अवसरः। महोदय, आरम्भे इदानीं लेखनं करणीयं, कथा रचनीया। तत्रापि कथा रचनायाम् अस्माकं या प्रतिभाशक्तिः अस्ति सा प्रतिभा तत्र विनियोक्तव्या इति उक्तवान्। तर्हि अस्मिन् अवधौ इदानीम् अहम् एकम् अवसरं ददामि। कल्पनां कर्तुम् एकं विषयं ददामि। सर्वेषां समीपे पुस्तकम् अस्ति, लेखनी च अस्ति न वा? इदानीं यं विषयं ददामि तस्य बहु समयः नास्ति, बहु समयः न दीयते। इत्युक्ते 10 निमेषं यावत् समयः दीयते लिखन्तु न। अल्पः एव लेखनीयः अस्ति। केवलं वाक्यद्वयं लेखनीयं, केवलं वाक्यद्वयं। तर्हि सर्वैः अपि लिख्यते किल? कः न लिखति? हस्तम् उपरि करोतु। लिखति सर्वे? सर्वेपि लिखन्ति? अस्तु। यथा महोदयेन, वैद्यमहोदयेन सूचितमस्ति, यः न लिखति तर्हि अर्धं प्रमाणपत्रं, पूर्णं प्रमाणपत्रं कथं दीयते? लेखन कार्यशालायां पूर्णभागः भवेत् ननु? तर्हि इदानीम् अहं लेखनार्थं विषयं ददामि। सर्वे सिद्धाः? परस्परं न द्रष्टव्यं। परीक्षा अद्य, इदानीमपि परीक्षा, भोजनानन्तरमपि परीक्षा अस्ति। यदि परीक्षायां
भवन्तः उत्तीर्णाः समीचीनतया ये सम्यक् लिखितवन्तः ते पुरस्कारं प्राप्नुवन्ति श्वः अद्य न। तर्हि अहं वैद्यमहोदयम् उक्त्वा गच्छामि। अस्तु, इदानीं लेखनीयमस्ति वाट्सप् सन्देशः लेखनीयः। शृणोतु, न उक्तवती अहम्, इदानीमेव न वाट्सप् सन्देशः लेखनीयः। यस्मै कस्मै अपि लिखतु, भवताम् अधीनं तद्। कल्पनां करोतु, लिखतु। वाक्यद्वयं लेखनीयं, केवलं वाक्यद्वयम्। अस्तु, सिद्धा? अस्तु, विषयः नास्ति। वाट्सप् सन्देशः, वाट्सप् मध्ये भवान् किं लिखित्वा प्रेषयति संस्कृतेन, कामपि उद्दिश्य लिखतु। यदि प्रियामपि उद्दिश्य लिखतु, प्रियमपि उद्दिश्य लिखतु। वाट्सप् सन्देशः केवलं वाक्यद्वयं, केवलं वाक्यद्वयम्। अधिकसमयः नास्ति। सर्वैरपि किं लिखितम् अनन्तरं वक्तव्यम्। अन्यस्य साहाय्यं न स्वीकरणीयम्। भवताम् अधीनमस्ति। केवलं वाक्यद्वयं लेखनीयम्। समाप्तं चेत् वदन्तु अनुक्षणं। यस्य शीघ्रं समाप्तं हस्तम् उपरि करोतु। समाप्तं? समाप्तम्, उत्तमं। भवतः नाम किम्? शशाङ्क। शशाङ्कस्य समाप्तम्, उत्तमम् उत्तमम्। समाप्तं? नाम किम्? हर्ष। समीचीनं। समाप्तं, समाप्तं। नाम राघव। अस्तु, बहु समयः नास्ति, केवलं निमेषद्वयं, निमेषद्वयं। समाप्तं, निमेषद्वयम्। एकः निमेषः, एकः निमेषः। मध्याह्नपर्यन्तं समयः न दीयते, भोजनपर्यन्तं। समाप्तं, समाप्तम्। अस्तु, बहूनां समाप्तं, येषां न समाप्तं हस्तम् उपरि कुर्वन्तु। सर्वेषां समाप्तम्। अस्तु अस्तु, इदानीम् एकैकेनापि भवतां पुरतः तत्र ध्वनिवर्धकमस्ति, तस्य उपयोगः करणीयः। वाक्यं यथा लिखितं तथा पठनीयं। वाक्यं यथा अस्ति तथा पठनीयम्। अहं परिशीलयामि पुनः। अस्तु, आरम्भं करोति? वदतु। अत्र, अनन्तरं तत्र, एवं। भवान् अत्र आगच्छतु। तत्र मैक् अस्ति। वाक्यमेव नास्ति। अहं पृष्टवती खलु, का न लिखितवान् इति। श्रुति नामः इति सखीस्य नामः। सख्याः नाम? सख्याः नाम। अहं बेङ्गलूरुनगरे गच्छामि, विवाहः अस्ति इति, अतः भवती आगच्छति वा इति। सा वदति अहम् आगच्छामि। केवलं वाक्यद्वयम्। बेङ्गलूरुनगरं गच्छामि, भवती आगच्छति वा? उत्तमम्। अत्र अत्र वदन्तु। अत्र एकम्, अत्र एकम्। अनुक्षणं यदस्ति तद् वदन्तु। पुनः इदानीं परिवर्तनं न करणीयम्। अत्र परिसरे स्वस्य भाषा परिष्कारार्थं कार्यशालां प्रचलति। सर्वे छात्राः आगच्छन्तु। आगच्छन्तु। उत्तमम् उत्तमं। भवान् इदानीम् आयोजकः अस्ति वा अत्र? न किल? गुरुः धन्यवाद समर्पणार्थं। येन प्रतिपादितम् अर्थं मया तेषाम् अर्थे अहं किं वा दातुं शक्नोमि। अतः वाक्पुष्पे एव सन्देशं ददामि। उत्तमं। यस्मिन् कस्मिन् अपि कार्यक्रमे भवत्याः धन्यवादसमर्पणम् आसीत्, नास्ति खलु? हरि ओम्, सुमध्याह्नं, कथं सन्ति भवन्तः? सर्वं कुशलं वा? वाक्यद्वयम् उक्तवती भवान्। अस्तु अस्तु अस्तु। किन्तु वाट्सप् मध्ये अनुक्षणम् एतावद् लेखितुं न शक्नुयात्, भवती यदुक्तवती। मे सख्याः कृते, हे सखी, अहं भवतीं नितरां स्मरामि, तेन समयः न लभ्यते, तेन एतत् मा चिन्तयतु यत् मया। वाक्यद्वयं केवलं। हे सखी,
त्वां नितरां स्मरामि कथं वा आत्मानं विस्मर्तुं शक्नोमि इति। तावदेव लिखितवती वा अथवा न? अद्य विद्यालये दिनद्वये व्यापिनी कार्यशाला अस्ति, सर्वे आगच्छन्तु। सर्वे आगच्छन्तु। अस्तु, शीघ्रं। हरि ओं मित्रम्, इदानीं कुशलं वा? कदा समागच्छति? कदा समागच्छति? अस्तु, अत्र अत्र क्रमशः चेत् तत्र निद्रा भवति वा अन्ते? न। हरि ओं मान्याः, मम नाम शशाङ्कः। भवन्तः कुशलिनः सन्ति इति भावयामि। ओह्, मम भगिनी कृते, भगिनी भवती स्वास्थ्य कथं सन्ति? भवत्याः स्वास्थ्यं कथम् अस्ति? भवत्याः पुत्रपुत्री च किं कुर्वन्ति? समीचीनं। भाषाविषये एतत् न चिन्तयन्तु इदानीं, यद् अनुक्षरं लिखितं तद् वदन्तु। एकं वर्षं जातं, भवती किमर्थं सन्देशं न प्रेषितवती? ओ, समीचीनं। हरि ओं भगिनी, भवती कथम् अस्ति? भवती मम शाटिका कदा ददाति? महोदय। प्रिय मित्र गुरुकिरण, भवतः स्वास्थ्यं कथम् अस्ति इदानीं? भवान् सम्यक्तया अध्ययनं करोति न वा? भवान् तदेव लिखितवान् वा? आम्, तदेव। अन्यस्य न पठितवान्? न। उत्तमम् उत्तमम्। भगिनि। हरि ओं मित्र, किं करोति इदानीं? कृपया मम कृते 100 रूप्यकाणि 100 रूप्यकाणि प्रेषयतु इति कृतवती अथवा 100 रूप्यकाणि ददामि इति उक्तवती? प्रेषयतु। मातु, अद्य मम कृते लेखनस्य अवसरः प्राप्तवान्। अहं मम पार्श्वे केवलं निमेषद्वयम् अस्ति। अहं सम्यक् अस्मि। निमेषद्वयम् अस्ति, वाक्यद्वयं समाप्तम्। शीघ्रं। हरि ओं, किं करोति भवान्? भवान् कुशलम् अस्ति इति अहं चिन्तयामि। समीचीनं। भो मित्र, भोजनं जातं वा? अद्य अहं पायसं निर्माणं कृतवान्, आगच्छन्तु, मिलित्वा भोजनं कुर्मः। हरि ओं भगिनी, किं करोति? मया श्रुतं ह्यस्तने ओस्टेड् परिणामः आगतमस्ति। ह्यस्तने ओस्टेड् परिणामः आगतम् आसीत्। फलितांशः आगतः। समीचीनं। नमो नमः मातः, भवत्याः चरणद्वयौ नमस्कारः। नमस्कारः। हरि ओं मित्र, मम गृहं प्रति आगच्छतु भोजनार्थम्। हरि ओं बन्धु, अद्य मन्दिरं गच्छामः। एकमेव वाक्यं। हरि ओं बन्धु, एकं। अत्र अत्र भगिनीषु निद्रा न करणीया। शीघ्रं शीघ्रम्। अत्र इदानीं बहुविधाः अभ्यासाः करणीयाः। नमो नमः। 29 दिनाङ्कतः 30 दिनाङ्कपर्यन्तं कार्यशाला भविष्यति, अतः सर्वे समये आगच्छेयुः। भवती लिखितवती वा अथवा केवलं पठति वा? पूर्णं लिखितवती। समीचीनं। मम प्रियमित्रम्, अहम् अद्य गृहे अस्मि, आगच्छन्तु, मिलित्वा भ्रमणार्थं गच्छामः। गच्छामः। भगिनी। हरि ओं भगिनी, सुमध्याह्नं, भवत्याः स्वास्थ्य कथमस्ति? अस्ति। हरि ओं भवेशः, भवान् किं करोति? श्वः भ्रमणार्थं बेङ्गलूरुनगरं प्रति गच्छामः वा? समीचीनं। अत्र अत्र अत्र। नमो नमः सखी, अहं भ्रमणार्थं गमिष्यामि, भवती अपि आगच्छतु। अभिषेक महोदय। हरि ओं भ्राता, श्वः भवतः ओएस्टेट् इत्यस्य परिणामः आगमिष्यति किल? तत्र उत्तीर्णः भविष्यति चेत् अहम् एकः सम्यक् उपहारः दास्यामि। अत्र। प्रणाम पिता, किं करोति अधुना? गृहे कुशलं सर्वे वा? समीचीनम्। अत्र इदानीम् अन्ये पृष्ठभागे ये सन्ति शीघ्रं शीघ्रं वदन्ति चेत् समीचीनम्। एक आवश्यकं। वदतु। सर्वेपि श्वः वैद्यवर्याणां कार्ययोजना समर्पयेयुः, अतः अवधानेन आनयन्तु इति सूचना। भवान् लिखितवान् वा इदानीं? वदतु, लिखितं वदतु। गच्छामः। अत्र
अत्र अत्र आगत्य वदतु, अत्र आगत्य वदतु। मम अग्रजायाः कृते अहम् इदानीं लघुकथालेखन कार्यशालायाम् अस्मि। समीचीनं। हा स्वाध्यायाभ्यासं कृतवान् किं सर्वं भवतः अधीनं। अत्र श्वः मम जन्मदिनम् अस्ति इति कारणात् मम गृहे कार्यक्रमः अस्ति, अतः भवती आगच्छतु। भवतः इदानीम् आसीत् वा धन्यवादकार्यक्रमे? न न न न न। हा अत्र भगिनि। हा प्राप्तवती इति समीचीनं। हा हा भोजनमस्ति वा न वा? अस्ति। हा जातं वा? ओ उत्तमं। हा हा अत्र निश्चयेन एवं न लिखति एव। किमर्थं वदतु? वाट्सप् सन्देशः प्रेषणीयः एषः न वा? निद्रां करोमि। समीचीनं। हा किं भविष्यन्ति वा? नो समवस्त्राणि न दत्तात्। त्रीणि वाक्यानि अभवन्। एकमेव। उत्तमम् उत्तमम् उत्तमं। सुभाष किल? सुभाष शुभजित् शुभजित्। पाठयन्ति वा? वाक्यद्वयं पृच्छन्ति। भवान् लिखितवान् वा अथवा इदानीं वदति वा? लिखितवान्। समीचीनम्। अत्र समाप्तं? न समाप्तम्। अत्र अन्तिमः वाक्यद्वयं वदामि। जातं। सर्वे करताडनं कुर्वन्तु। समीचीनं। पश्यतु, वाट्सप् सन्देशः लेखनीयः इत्युक्ते अस्माकं मनसि काञ्चित् कल्पनां कृतवन्तः वयं, किन्तु वयम् इदानीं लेखितुम् इच्छामः यथा कथमपि न। अस्माभिः कथालेखनस्य अत्र कार्यशाला अस्ति, नाम कथालेखन कार्यशाला इत्येव अस्ति, लेखनं। तस्मात् कथा भवेत् इत्युक्ते काचित् कल्पना स्यात्। सा कल्पना किञ्चित् विशिष्टा स्यात्। कविः अस्ति इति वदन्ति किल? अस्माकं कवेः च कः भेदः? वयं यान् शब्दान् लिखामः, यान् शब्दान् वदामः, तानेव शब्दान् लिखति कविः, किन्तु तानेव शब्दान् विविधैः विन्यासैः उल्लिखति कविः। विविधैः विन्यासैः न वा? एषा कविरचना अस्ति। अस्तु, वयं कवयः न इदानीं, किन्तु उत्तमः कविः भवितुम् इच्छामः, उत्तमः रचनाकारः भवितुम् इच्छामः, निर्माता काव्यनिर्माता भवितुम् इच्छामः। तर्हि अस्माभिः कल्पना करणीया, विशिष्टा कल्पना करणीया। इदानीं बहु सन्देशाः आसन्, विविधाः सन्देशाः, तत्र भिन्न भिन्न सन्दर्भः आसीत्।
इदानीम् अहं समये अस्मिन् समये पुनः अपि रचनायाः अभ्यासार्थम् इदानीं विषयं प्रददामि। अहं ददामि, विषयं ददामि। भवन्तः न्यूनातिन्यूनं 5 वाक्यानि लिखेयुः, किन्तु द्वौ मिलित्वा अथवा द्वे मिलित्वा लेखनीयम्। अस्तु, शक्यते वा? द्वयोः मेलनेन अत्र अहं यं विषयं ददामि प्रायः तत्र 6 वाक्यानि न्यूनतमरीत्या 6 वाक्यानि वा भवेयुः। अधिकं लेखितुं शक्नुवन्ति, किन्तु प्रबन्धं न, तावन्तं समयं न ददामि। अस्तु, द्वयोः गणः भवतु। तत्र शक्यते वा? द्वौ शक्यते वा? तत्र जातम्। ओहो, पूर्वमेव गणं कृतवान्। अत्र शक्यते खलु? एका अवशिष्टा भवति वा? अत्र न, एका अवशिष्टा भवति। अत्र कति जनाः सन्ति? विवेकानन्द महोदय तत्र गच्छतु, यदि एतदस्ति। भगिनी तत्र उपविशतु। यदि आवश्यकम् आसन्दं स्वीकरोतु, अत्र आसन्दः अस्ति। अस्तु, इदानीं भवतोः द्वयोः गणः, द्वयोः मिलित्वा करणीयः अस्ति। इदानीं गणं कृतवन्तः खलु? तत्र एकः लिखतु वाक्यम्। अहं यदि इदानीं वाक्यं वदामि, द्वौ मिलित्वा कुरुतः, एकः लिखतु। अस्तु, वाक्यं वदामि। कश्चन कूपे पतितः अस्ति। कश्चन कूपे पतितः अस्ति। कूपे पतितः अस्ति। भवतोः द्वयोः गणः खलु महोदय? द्वौ अपि न, एकः लिखतु। द्वयोः मिलित्वा एकः गणः। अतः तथा लिखन्तु। अस्तु, वाक्यमस्ति, चिन्तयन्तु भवन्तः। कश्चन कूपे पतितः अस्ति। लिखन्तु। अग्रिमं लिखन्तु भवन्तः। कश्चन कूपे पतितः अस्ति। किं करणीयम्? किमर्थम्? अग्रे लिखन्तु भवन्तः। अतः द्वयोः अपि अभिप्राय वितरणं भवेत्। अंकाः दीयन्ते। ये सम्यक् कुर्वन्ति तेषां पुरस्कारः भविष्यति खलु? बहु समयं न ददामि। इदानीम् इतः परं निमेषत्रयमस्ति। 3 निमेषाः।
समाप्तम्। मित्राणि, केवलम् एकः एव निमेषः अस्ति, एकः एव निमेषः। समाप्तम्। उत्तमम् उत्तमम्। समाप्तम्। अस्तु, समाप्तं। सर्वे सिद्धाः? अस्तु, इदानीं गणे एकः पठेत्, एकः पठेत्। अस्तु, सिद्धम्। इदानीं प्रथमगणः कः पठति? भवन्तः पठन्ति? अस्तु, पठेत। अनन्तरं द्वितीयः सिद्धः भवतु, शीघ्रं। भवान् एव इति न, यः कोऽपि शीघ्रं सिद्धः भवति सः कथयतु। कश्चन हरिओम्, इतः परं लेखनं नास्ति, समाप्तम्। अतः सर्वैः श्रोतव्यम्। कश्चन कूपे पतितः अस्ति, सः वदति मां पाहि, अहं जले पतितोऽस्मि। कोऽपि अस्ति वा कूपस्य समीपे? शीघ्रम् आगच्छतु, मां रक्षतु। कोऽपि नागच्छति चेत् अहं मरणं प्राप्नोमि। अनन्तरं कोऽपि तत्र न आसीत् समीपे कूपस्य, तस्मात् स भगवन्तं स्मृतवान्, भवान् एव मां रक्षतु। उत्तमम् उत्तमं, समीचीनं समीचीनम्। अस्तु अस्तु, अन्य कोऽपि शीघ्रं। द्वितीयगणः कः? सिद्धः कश्चन नाम वदतु। मम रवीन्द्र। रवीन्द्र। कश्चन कूपे पतितः अस्ति, सः सहायार्थं शब्दं करोति, परन्तु कोऽपि नास्ति चेत् सः सोपानमार्गेण आगतवान्। त्रिषु वाक्येषु समापितवान्। एषा अनन्त्यकथारचना। अतः यः समापयति सः बाह्यः, औट्। यः कथां समापयति सः बाह्यः, औट्। रूल् पूर्वं न उक्तम्। अस्तु अस्तु अस्तु। वाक्यत्रये अहम् उक्तवती किल, षड्वाक्यानि भवेयुः किल, तद् न अनुसृतवान्। अस्तु, अन्य अत्र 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 आरम्भः भवतु। अत्र एको कथयति। अयि कूपे पतितो अयं जीवः कथं वा त्रामः? मम बुद्धौ विचारः यत् वेतसीलतायाः रज्जुं कृत्वा वयं निष्कासयामः। रे कथं वेतसीलता? सा तु त्वदाधिकी कोमलिनी। तर्हि किं वा कुर्मः? अहं दण्डम् आनयामि। तर्हि दण्डेन किं वा कुर्मः? रे एवं कुर्मः, लघु लघु खण्डेन सोपानानि निर्मापयामः। सोपानानि वेतसीलतायां बन्धनं कृत्वा वयं निष्कासितुं शक्नुमः। उत्तमम् उत्तमम्। किन्तु तावति काले सः जीवेत् खलु, कूपे पतितः। समीचीनम्। अन्ये इदानीम् अत्र अत्र तत्र कश्चन जनः आगत्य उदं दृष्ट्वा पृष्टवान्, अत्र त्वं अहं दूरवाण्यां मग्नः सन् गच्छन् आसम् इत्यतः अनवधानेन गच्छन् सन् कूपे पतितवान्, अतः त्वं मां रक्ष। श्रुत्वा सः जनः रज्जोः अन्वेषणार्थम् इतस्ततः अवलोक्य रज्जुम् आनीय तस्य रक्षणं कृतवान्। उत्तमम् उत्तमं, समीचीनम्। इदानीम् अत्र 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 भगिन्यः। कश्चन कूपे पतितः अस्ति, सः मां रक्ष इति आह्वयति स्म। तदा तस्मिन् समये एकः पथिकः आगत्य कूपे विद्यमानं जनं दृष्टवान्, तथा तं रक्षितुं रज्जुम् आनीतवान्। रज्जुं सहायेन तस्य उद्धारं कृतवान्।
तदनन्तरं पतनस्य कारणं किम् अस्ति इति पृष्टवान्। अनन्तरं सः अवधानेन पतितम् इति उत्तरं दत्तवान्। समीचीनं समीचीनं। हा कश्चन कूपे पतितः अस्ति हा। भ्रमवशात्। अरे भवान् कथयति तत्र एकः अस्ति, अहं तं पश्यामि पार्श्वे पार्श्वगणः। कश्चन सः कूपे एव उक्तवान् भवतः मुखात् अशरीरवाणी आगता। कश्चन अनन्तरम् अवकाशः। हा कश्चन कूपे पतितः अस्ति, हा। सा एकः मण्डूकः अस्ति। आवां द्वौ दण्डौ योजयित्वा तस्य निष्कासनं हेतु प्रयासरतः आसन्, परन्तु सः मण्डूकः दण्डे उपरि उपविष्ट्वा पुनः कूपे एव पतितवान्। आवां चिन्तितवान् किं कुर्मः। आवाभ्याम् एकः तैरकः अस्ति, सः कूपे गत्वा मण्डूकेन साहाय्यम् आचरन्ति। साहाय्यं कृतवान्। समीचीनं समीचीनं समीचीनं। अत्र अत्र कथयति वा? हा किं नाम? स्वीकरोतु ध्वनिवर्धकम्। कश्चनः कूपे चटकः पतितः। अत्र अत्र काचित् भगिनी सिद्धा अस्ति। अनन्तरं तत्र कूपे या पतिता अस्ति सा मम मित्रमस्ति। कश्चन अत्र उक्तं कश्चन कूपे पतितः अस्ति। सः मम मित्रमस्ति। अस्तु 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 अस्तु। कूपे यः पतितः अस्ति सः मम मित्रमस्ति। तस्य उद्धारार्थम् अहम् आदौ जनान् आहूतवती। जनाः तस्य रक्षणार्थं प्रयासः कृतवन्तः। तस्य स्थितिः शोचनीयः जातः अस्ति। अतः अहं रोदनं कृत्वा तं वैद्यालयं नीतवती। वैद्यालये सः सुस्थः अभवत्। समीचीनम्। इदानीं महोदय कश्चन कूपे पतितः अस्ति भ्रमवशात्। वर्षाकाले वृष्टि अधिका अभवत्, सर्वत्र जलं प्रवहति। कोऽपि आपतितया नैव स्थातुं शक्यते। तत्रैव मण्डूकः आसन्। सः तरणं यः पतितः सः तरणं तु जानाति एव। एवं तत्रैव मण्डूकेन सह क्रीडनमेव कृतवान्। एवं आनन्दं प्राप्त्वा बहिः आगतवान्। समीचीनं। अत्र भगिनीनां सिद्धा अस्ति। अनन्तरम् एतस्य अनन्तरं अहं प्रातः भ्रमणार्थम् अगमन्। तत्र भवानेव लिखितवान् वा सोऽपि साहाय्यं कृतवान् वा? भवतः मित्रमस्ति खलु। विचारः तस्य एव। अस्तु लेखनं तस्य। अस्तु तत्र अहम् अद्राक्षम् एकः जनः कूपे पतितः। वयं तत्र यदा कूपं प्रति गतवान् तदा तत्र जलमेव नासीत् कूपे। तदा अहं पृष्टवान् कुतः भवान् अत्र पतितः? जलस्य आनयनार्थं कुतः पतितः? न सः न उक्तवान् किल। खेदः। तदा सः उक्तवान् मम भार्या तत् स्वर्णहारं यच्छति इति, अतः अहं सुवर्णारं दत्तवती इति कारणात् पतितः याञ्छति। यच्छति नाम ददाति, वाञ्छति। अतः कूपे पतितवान्। धनं नासीत्। उत्तमम् उत्तमं समीचीनम्। अत्र भगिन्यः इदानीम् अनन्तरं तत्र भगिनी शीघ्रं भगिन्यः आगच्छन्तु। भवतां न समाप्तं खलु? शीघ्रम् आगच्छन्तु, वदन्तु शीघ्रं। कश्चन कूपे पतितः अस्ति। सः रोदनं कुर्वन् आसीत्। तस्य रोदनम् आवां श्रुतवत्यौ। आवाभ्यां किं जातमिति तस्मै पृष्टं। सः अन्धः आसीत् इत्यतः कूपम् अदृष्ट्वा पतितवान्। एवं तस्य सहायं कर्तुं रज्जुं तत्र स्थापितवत्यौ। एवञ्च रक्षितवन्तौ। तस्य रक्षणम् उत्तमं समीचीनम्। अत्र इदानीं कोऽपि उक्तवान् किल? अत्र समाप्तम्। एषः सिद्धः नास्ति, वदतु। अभिषेक विवेकानन्द। कश्चन कूपे पतितः अस्ति इति अहं दृष्टवान्। तदानीं यदा तस्य रक्षणार्थं पार्श्वस्थ रज्जु आदिकं किमपि स्वीकृत्य अहं गतवान्,
तदानीं सः उक्तवान् ए मास्तु मास्तु अहं क्रीडनसमये मम कन्दुकः कूपे पतितमस्ति अतः साक्षात् अहं तत् आनेतुमेव कूपम् आगतवान् अहं कूपात् बहिः गन्तुं समर्थः अस्मि अतः चिन्ता मास्तु इति उक्तवान् भवान् आनन्देन आगतवान् समीचीनं अत्र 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 भगिनी भवत्या समाप्तं वा वदन्तु तर्हि शीघ्रम् एकः चटकः कूपे पतितमस्ति तस्य शरीरं खिन्नं जातम् अतः कूपे कापि अस्ति वा मम साहाय्यं करोतु इति आहूतवती तत्र हस्ती आगत्य तस्य साहाय्यं कृतवान् समीचीनम् अत्र दर्शकः नास्ति मम अत्र एतत् पिपिटि अस्तु एषः कालांशः कियत् पर्यन्तं वदतु एकवादनपर्यन्तमस्ति वा अथवा विलम्बः भवति वा विलम्बः भवति चेत् अस्तु अस्तु इदानीं कति छात्राः स्मः वयं कति छात्राः स्मः 50 सम्यक् गणना आवश्यकी अतः शीघ्रं यदि 1 2 3 जानाति वा संख्यां जानाति वा तर्हि कथयतु शीघ्रम् एकं द्वादश त्रयोविंशति त्रयस्त्रिंशत् चतुश्चत्वारिंशत् जनाः स्मः नाम 44 अस्तु तर्हि तत्र कति जनानां गणं कर्तुं शक्नुमः 5 जनाः अथवा कति 4 चत्वारः मिलित्वा एकः गणः अस्तु चत्वारः अथवा चतस्रः मिलित्वा अत्र चिन्तयन्तु हरि ओम् इदानीं काचित् कथा अस्ति अत्र अर्धकथा अस्ति एषा कथा अर्धा अस्ति एतस्य पूरणं करणीयमस्ति केवलम् उपवेशनं न 4 मिलित्वा समीचीना कथा रचनीया अस्ति किन्तु अस्माकं कल्पनाम् इतोपि विस्तारयन्तु वयं केवलं कदाचित् कथं पश्यामः इत्युक्ते एकः पतितः अस्ति सः आहूतवान् अङ्गतवान् तं मुनितवान् बहिः आनीतवान् न कथायाः काचित् शैली भवति न तां शैलीं किञ्चित् इतोपि सम्यक् रूपेण कर्तुम् इच्छामः वयं लेखनकला नाम अस्माभिः पुनः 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 परिष्करणीया अस्ति इदानीम् आरम्भे वयं भिन्नभिन्नरूपेण कल्पनां कृतवन्तः किन्तु अत्र अपि काचित् कल्पना करणीया अस्ति अग्रे एषा कथा अस्ति अत्र पश्यन्तु एकदा यदुवीरः नाटकं द्रष्टुं गतवान् किं द्रष्टुं गतवान् नाटकं कः गतवान् यदुवीरः तत्र आसीत् रात्रेः द्वितीयं प्रदर्शनं सेकेंड शो द्वितीयं प्रदर्शनम् आसीत् नाटकस्य द्वितीयं प्रदर्शनम् आसीत् समाप्ति समये मध्यरात्रः आसीत् नाटकस्य द्वितीय दर्शनं किल सेकेंड शो अतः अत्र मध्यरात्रः आसीत् यदुवीरः ततः द्विचक्रिकया सुदूरे स्थितं स्वगृहं प्रति प्रस्थितवान् तस्य गृहं दूरे अस्ति अतः मध्यरात्र समये सः द्विचक्रिकया गच्छन् आसीत् विद्युतः अभावात् मार्गदीपाः अपि न ज्वलन्ति स्म तन्नाम विद्युत् न आसीत् तस्मात् मार्गदीपाः अपि न आसीत् अन्धकारः आसीत्
मार्गः जनरहितः नीरवश्च आसीत्। जनरहितः इत्युक्ते कोऽपि जनः नासीत् तत्र। नीरवश्च, नीरवः नाम कोऽपि शब्दः अपि नास्ति, सर्वे अपि निद्रां कृतवन्तः। तादृशः समयः आसीत्। तदा कुतश्चित् चीत्कारशब्दः श्रुतः, भोः कोऽपि मां रक्षतु इति। यदुवीरः वेगेन तद् अभिमुखं गतवान्। यस्मात् शब्दः श्रूयते तदभिमुखं सः गतवान् इति कथा, अर्धकथा अस्ति। एतस्याः कथायाः पूरणं करणीयं चतुर्भिः अथवा चतुस्रभिः मिलित्वा अत्र करणीयम् अस्ति। चतस्ॄणाम् एकः गणः, चत्वारः अत्र चतुर्णाम् एकः गणः। तथा कृत्वा शीघ्रं शीघ्रं समापयन्तु, अतिशीघ्रं। यावत् शीघ्रं भवन्तः समापयन्ति तावत् शीघ्रं भोजनम्। अस्तु, आरब्धुं शक्नोति शीघ्रम्। चतुर्णां गणः, भगिनी भवत्योः गणः नास्ति? द्वे नास्ति वा? अत्र द्वौ तर्हि अवशिष्टौ का अस्ति अत्र? चतुर्णाम् एकः गणः। एषः पुत्रः अस्मिन् अन्तर्गते। भवान् पुत्रः न दृश्यते वा? अत्र न आरब्धमेव भवतां, चर्चापि न आरब्धा। एकैकः न, चत्वारः मिलित्वा। चत्वारः मिलित्वा शीघ्रं शीघ्रं।
समाप्तं वा न शीघ्रं समाप्तं लिखतु लिखतु शीघ्रं सिद्धम् उत्तमम् एकस्य गणस्य जातम् इदानीं शीघ्रं शीघ्रं न सः एवमेव उक्तवान् वा भवतु इति शीघ्रं भोजनार्थं गन्तव्यमस्ति पुनः पठनीयमस्ति कति गणाः सन्ति अत्र 1 2 3 4 5 6 7 8 9 10 10 गणाः सन्ति 10 गणेषु अपि शीघ्रं अस्तु येषां न समाप्तं तत्रैव समापयन्तु पर्याप्तम् अस्तु भवतां समाप्तम् आगच्छतु यः गणः पठति पूर्वम् अभिषेक पठितवान् विवेकानन्द पठितवान् यः न उक्तवान् सः वदतु भवान् न पठितवान् खलु आरम्भं करोतु तत्र गमनसमये मनसि भीतिः आगता अस्ति कदाचित् तत्र प्रेतः भवेत् कदाचित् चोरः अपि भवेत् पुनः कदाचित् कः सहायतार्थं वास्तवेन आसीत् इति चिन्तितवान् तदानीं यदुवीरः वीररूपेण तस्य सहायार्थं गतवान् किञ्चित् दूरे गुप्तरूपेण तत्र वास्तवेन किम् अस्ति इति यदा दृष्टवान् तदानीं पृष्ठभागतः तस्य नाम चौरस्य एकः मित्रमागत्य यदुवीरस्य सर्वं चरितवान् अनन्तरं त्वं भीरुरूपेण त्यक्तवान् समाप्तम् ओ उत्तमं भवता नाम किं महोदय भवता नाम मौसम ओ कुतः आगतवान् उत्कलतः समीचीनम् उत्तमम् अन्यः गणः कः भवान् तत्र कोऽपि 8 वर्षीयः बालकः आसीत्
सः बालकः रोदनं कुर्वन् आसीत्। तं यदुवीरः पृष्टवान्, भवान् अत्र रोदनं किमर्थं कुर्वन् अस्ति? रोदनं मास्तु, एतां कूपीं स्वीकरोतु, आदौ जलं पिबतु, अश्रूणि मार्जयतु। अधुना तं पृच्छति, भवतः नाम किं? सः वदति, मम नाम हर्षः, अहम् अत्र नाटकं द्रष्टुम् आगतवान्। अहं मम बान्धवैः सह आसम्, किन्तु जनसमृद्धः बहु आसीत्, अतः अहं तेभ्यः पृथक् अभवम्। अधुना मम साहाय्यं करोतु इति उक्तवान्। समीचीनं। यदुवीरः साहाय्यं कृतवान्। आम्। उत्तमं। नाम राघव। द्वितीयगण। अस्तु, भवतां भवती एव न, अन्य का पठति? भवत्याः नाम? ऋषिता। यदुवीरः वेगेन तद् अभिमुखं धावितवान्। एकः म्रियाणः वृद्धः तेन दृष्टः। स वृद्धः वदति, भवान् मम साहाय्यार्थम् आगतः, अतः इदानीम् अहमपि भवतां साहाय्यं कर्तुम् इच्छामि। यदुवीरः भवति, रे भवतः एकः पादः यमलोके, एकः पृथिव्याम् अस्ति, भवान् कथं मम साहाय्यं करिष्यति इति। मम उपरि, वृद्धः वदति, मम उपरि कुबेरस्य कृपा, साक्षात् कृपा वर्तते, तुभ्यं समर्पयामि सर्वं। कुत्र? शीघ्रतया वदतु। मैसूरु नगरे एका वाटिका अस्ति। वाटिकायां बहूनि वृक्षाणि सन्ति। वृक्षेषु रक्तपाटलानि सन्ति। तेषाम् अधोभागे पर्णकुटीरम् अस्ति। पर्णकुटीरं अरे शीघ्रं वदतु, अग्रे। पर्णकुटीरस्य खननं कुर्मश्चेत् तत्र एका कुञ्चिका अस्ति। कुञ्चिका अत्र अस्ति, ताला स्वयमेव अन्वेषयतु इति। ओ, पुनः अपि कथा लेखनीया अस्ति। समीचीनं। पार्ट् टु। यथा चलनचित्र भवति खलु, पार्ट् 1 मध्ये एतावदेव दर्शनी, अनन्तरं 2 आगे देखिए। अस्तु, नाम किं? मम नाम आदर्श जैन। भवान् पूर्वम् उक्तवान् न? एकवारम् उक्तवान्। भवतां गणे कः न उक्तवान्? मुखमेव न उद्घाटितवान्। एषा तु कदापि न उद्घाटितं करोति। भवान् वदतु। किं नाम अस्ति? नीलयुतकस्य? नमन जैन। ओ, तत्र सः दृष्टवान्, वृक्षस्य अधोभागे एकः बालकः आसीत्। सः भयभीतः आसीत्। भवद्भिः इदानीं न लेखनीयं महोदय, पुनः सम्भाषणं न करणीयं, श्रोतव्यं। तर्हि महोदय, यतोहि तत्रैव सिंहः एव अन्ये हिंसकः पशवः आसन्। यदि वीरः अपि आदौ तु तान् दृष्ट्वा भयभीतः जातम्। अनन्तरं सः स्वकीय शक्ति जागृति कृतवान्। सिंहेन सह युद्धं समर्थः नास्ति सः, परन्तु संस्कृते अपि सूक्ति अस्ति, बुद्धि यस्य बलं तस्य। सः अग्निज्वालित्वा सिंहम् एवं अन्य हिंसक पशूनां पार्श्वे गतवान्, ततः सर्वे पलायित अभवत्। अनन्तरं बालकस्य एव रक्षणं जातम् एव, हिंसापि न अभवत्। तर्हि बुद्धि उपयोगं कृत्वा एषा सूक्तिः अपि स्वजीवने वास्तविक प्रयोगः कृतवान् एवं अहिंसा परमो धर्मस्य परिचयः अपि दत्तवान्। उत्तमम्। इदानीं प्रथमं भगिनी, अनन्तरं भवतां विलम्बेन समाप्तं। भगिनी, तत्र एका स्त्री आसीत्, तस्याः का पठति? सा। अस्तु। भवत्याः नाम किं भगिनी? शारदा इति। शारदा।
तत्र एका स्त्री आसीत्, तस्याः अपघातः जातः आसीत्। एवं यदुवीरः पृष्टवान् तस्यै किं जातमिति। सा उक्तवती, मम अपघातः जातः, अत्र न कश्चन अस्ति मां रक्षयितुं, मम बहु पीडा जायमाना अस्ति, मां रक्षयतु इति। एवं यदुवीरः उक्तवान्, मया सः आगच्छतु इति। सा तस्याः द्विचक्रिकायाः पृष्ठे उपविष्टवती। सः यदुवीरः तां नीतवान्। एवं तदनन्तरं तत्क्षणे एव विद्युत् दीपम् उज्ज्वलितम् आसीत्। तदानीं यदुवीरः यदा पृष्ठभागे दृष्टवान्, तस्याः मुखं बहु विकृतम् आसीत्। एवं तद्दृष्ट्वा यदुवीरः द्विचक्रिकातः पतितवान्, एवं च भयात् ततः पलायनं कृतवान्। समीचीनं। यदुवीरमेव धावितवती। अस्तु, इदानीम् अस्मिन् गणे उक्तवन्तः। अनन्तरं भवती अनन्तरम् कः पाठकः? तत्र तेन दृष्टं तस्य महिलामित्रं तस्य नाम्ना आह्वयति। यदुवीरेण दृष्टं, भो भवति अत्र एतादृशे अन्धकारे कुतः? महिलया उक्तम्, अहमपि रूपकं द्रष्टुम् आगतवती। एवं नाटकस्य स्थाने रूपकम् अभवत् इदानीं जातम्। एवं घण्टात्रयं तेषां वार्ता जाता। एवमेव। तदनन्तरं यदुवीरं तस्य महिलामित्रस्य पितुः दूरवाणी आगता। तेन यदुवीरम् उक्तं, भो तस्याः तु घण्टा चतुष्टयं प्रागेव मरणम् अभवत्। तर्हि यदुवीरेण पृष्ठम् अदृष्ट्वा साक्षात् धावनं कृतं, तथा च हनुमान चालीसायाः पाठः कृतः। हनुमान् आगतवान्, रक्षितवान्। अस्तु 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 भगिनी भवत्याः नाम किं महोदय? दिव्यांश। भगिनी भवत्याः नाम? आरती। यदुवीरः चित्कारं श्रुत्वा तत्र गतवान्। तदा सर्वेपि शृण्वन्तु इदानीं। तत्र इदानीं कथामपि शृण्वन् अस्ति महोदय, भवतां वैद्य महोदय, प्रमुख महोदय। अतः पुरस्कारः आवश्यकः वा न वा इति चिन्तनीय भवद्भिः। तत् सम्यक् पठनीयम्। तदा तत्र सः दृष्टवान्, एका स्त्री एकस्मिन् वृक्षस्य समीपे स्थित्वा रोदनं कृतवती आसीत्। सा धवलवर्णस्य शाटिका धृतवती, तस्याः उन्मुक्तकेशः आसीत्। यदुवीरः ताम् आहूतवान्, भो भगिनी अत्र भवती किं करोति? अस्मिन् अन्धकारमय नीरवश्च रात्रौ किमर्थं रोदनं करोति? भवत्याः गृहं कुत्र अस्ति? भवत्याः कृते किमर्थं सहायम् अपेक्ष्यते चेत् वदतु। यदुवीरस्य वचनं श्रुत्वा सा स्त्री यथा यदुवीरस्य सम्मुखम् आगतवती, यदुवीरः तां दृष्ट्वा आश्चर्यः अभवत्। किमर्थम् इत्युक्ते सा महिला यदुवीरस्य स्त्री एव आसीत्। यदुवीरस्य स्त्री एव श्वेतवर्ण शाटिकां धृत्वा आगतवती। अस्तु, अन्य कः पठति? ऋषिगण। ऋषि वा तस्य नाम? ऋषि। ऋषि। तत्र एका श्वेतशाटिकां धृतवती सीमन्तिनीम् अद्रक्षुः। तां वीक्ष्य यदुवीरः अप्राक्षेत्, अत्र त्वं किं करोषि? रात्रौ एवं विहरणम् अत्र न हिताय, अतः त्वम् इतः स्वगृहं साधयतु। तस्य वचः श्रुत्वा तत्र बहुभ्यः दिग्भ्यः निनादः श्रूयमानः अश्रूवन्। तदा स नारी अवदत्, हे जन, त्वं मा गच्छ, त्वम् अस्मात् मार्गात् मा गच्छ। तदानीमेव उच्चैः झञ्झावातेन सह विद्युतः प्रकाशेन सह अपतत्। उत्थानात् परं सः एव दृष्टवान् यत् सः महिला अदृश्या अभूवन्। स तस्या सीमन्तन्याः वचांसि अपरिपालयन्
अग्रे गच्छन् आसीत्। अकस्मात् तावत्पर्यन्तं तस्य पुरतः एकः महान् वृक्षः अपतत्। कथा समाप्ता। कथा समाप्ता इत्येव न ज्ञाता खलु। अस्य कथायाः शिक्षा एवम् अस्ति, पुरा कृतानि कर्माणि कर्तारमनुगच्छन्ति इति अस्य कथायाः शिक्षा वर्तते। एवं तर्हि अस्माभिः तु अनुभूतिः न जाता। समीचीनम्, अस्तु अस्तु, सम्यक् एव, उत्तमम्। यः वदति सः उत्थाय किञ्चित् तस्य प्रस्तुतीकरणं करोतु, सम्यक् भवति। अस्तु, सम्यक्। इदानीम् अस्य अत्र अत्र एकः गणः अस्ति, अनन्तरं भवतां नाम नाम श्रुति अभवत् महोदय। स्त्री दृष्टवान्। स्त्री वदति, मम पुत्रं रक्षयतु, सः अर्धमृतो अस्ति। सः वेगेन तं पुत्रं नीत्वा समीपस्य वैद्यालयं प्रति गच्छति। चिकित्सकं प्रति वृत्तान्तं श्रावयति। चिकित्सकः वदति, तं रक्षयामि, अत्र कोऽपि नास्ति। सन्देहं कृत्वा मातरं प्रति पश्यति। तत्र चिकित्सकः यदुपरि प्रति वदति यद् माता अत्र एव मनोरुग्णालये निवसति। सा भ्रान्ता सन् सर्वेषां कृते एवमेव वदति। तस्याः बालकः बहुकालपूर्वमेव मृतवान्। यदुवीरः तत् श्रुत्वा सर्वं दृष्टान्तं ज्ञात्वा निश्चितभूत्वा स्वीयकार्यं गतवान्। उत्तमम् उत्तमं, समीचीनं। महोदय नाम? मुकेशः। मुकेश। तत्र गत्वा यदुवीरः दृष्टवान्, एकः पथिकः द्विचक्रिकातः अपतत्। तत्र एकः अन्धव्यक्तिः करदीपं स्वीकृत्य गच्छन् आसीत्। यदुवीरः तं पृष्टवान्, त्वं कुत्र गच्छसि? सः उक्तवान्, कोऽपि साहाय्यार्थम् आहूयति, तस्य रक्षणार्थं गच्छामि। यदुवीरः प्रति वदति, भोः भवान् तु दिव्यचक्षु जनः अस्ति, किमर्थं करदीपं धृत्वा गच्छति? समाप्त। कुत्र गच्छति? सेकेंड पार्ट। सेकेंड पार्ट। अस्तु अस्तु, एवं कथा दर्शिता, अस्माभिः काचित् कल्पना कृता, किन्तु कल्पनाकरणसन्दर्भे अस्माभिः भाषाविषये अपि चिन्तनीयमस्ति। अस्माकं भाषा अत्यन्तं सरला भवेत्, नाम ये कथां पठन्ति ते सम्यक् जानीयुः। तन्निमित्तम् अतः लेखनं नाम काचित् कला, सा कला सम्पादनीया चेत् पुनः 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 लेखनीया। केवलं पठति चेत् लेखनकलां ज्ञातुं न शक्नुमः, केवलं वदति चेदपि ज्ञातुं न शक्नुमः। ह्यः यथा उक्तवान् किल, यदि द्विचक्रिकायाः अभ्यासः करणीयः, द्विचक्रिकां गृहीत्वा द्विवारं त्रिवारं पतित्वा व्रणं प्राप्य तदनन्तरमेव अभ्यासः सम्यक् भवति। तस्मात् अतः इदानीं भवन्तः 44 छात्राः सन्ति, सर्वेपि स्वलेखनकलायां निपुणतां प्राप्नुयुः। न केवलं निपुणतां, स्वकीयां प्रतिभां योजयित्वा कल्पना विस्तारं च कुर्युः। विस्तारः भवेत्, इतोपि जगत् बहु बृहत् अस्ति, महत् अस्ति। अतः कल्पनां कुर्वन्तु। एकैकः अपि अत्र उपविश्य अहं कुबेरस्य समीपं गन्तुं शक्नोमि, नाम मनः तत्र सर्वत्र प्रेषयतु, इतोपि विस्तारं करोतु। तदा एव वयम् उत्तमां कल्पनां कर्तुं शक्नुमः। अस्माकं कथायां सारल्यं तथा लालित्यम् आनेतुं शक्नुमः। तादृशीं कलां ज्ञातुम् इतोपि अस्माभिः
लेखनीया। अतः वयम् अत्र इदानीम् अस्मिन् समये एतां गोष्ठीम् अथवा एतम् अवधिं समापयामः प्रायः। तदनन्तरं मध्याह्ने पुनः अपि अस्माकम् अभ्यासः अस्ति। तस्मिन् समये इतोपि सम्यक् कर्तुं वयं शक्नुयामः। गणः अस्ति इदानीमेव, किन्तु तस्मिन् सन्दर्भे वयम् इतोपि 6 गणान् कुर्मः। केवलं 6 गणाः तत्र कति भवन्ति प्रायः इति चेत् एकैकस्मिन् गणे 6 वा 7 वा भवेयुः। 7 भवन्ति चेत् 2-3 अधिकाः भवन्ति, तत्रैव पुनः अन्यान् योजयामः। अस्तु वा? अतः गणशः उपविश्य पुनः चिन्तयामः। कथा भिन्ना, कथापि भिन्ना, एकैकस्यापि कथापि भिन्ना। तथा वयं चिन्तयित्वा उत्तमां कथां रचयामः। धन्यवादः। एतावत्पर्यन्तं श्रुत्वा, कथां श्रुत्वा निद्रां न कृतवन्तः किल? अतः इदानीं बुभुक्षया पीडिताः स्मः। वयं भोजनार्थं गच्छामः। धन्यवादः। एतावता समयेन अस्मान् उद्बोधितवत्यः आचार्याः शान्तला विश्वासवर्याः, अतः ताः कृते धन्यवादान् सान्दर्भिकान् समर्पयामः। अत्रैव द्वितीयसत्रमिदं परिसमाप्तिमेति। पुनः मध्याह्ने 2 वादने अत्रैव समये समवेताः भवेम, येन तृतीयस्यापि सत्रस्य वयं लाभं प्राप्तुं शक्ष्यामः। अतः सर्वे अनुरुन्ध्यन्ते समये पुनः प्रत्यायान्तु इति। सपाद 2 वादने सर्वेपि अत्र उपस्थिताः भवन्तु। साक्षात् सत्रस्य आरम्भम् अत्रैव कुर्मः। सर्वेपि अधुना भोजनार्थं गच्छन्तु। भोजनं कृत्वा अत्र प्रत्यागच्छन्तु। सपाद 2 वादने साक्षात् आरम्भः भविष्यति।